वसुदेव सुतं देव कंस चाणूरमर्दनम देवकी परमानंदन कृष्णं वंदे जगद्गुरुं। ओम श्री परमात्मने नमः। श्रीमद्भगवद् गीता अथ पञ्चदशोऽध्यायः। श्री भगवानुवाच ऊर्ध्वो मूलमधःशाखं अश्वत्थं प्राहुर्व्यव्ययम् छन्दांसि यस्य पर्णानि यत्संवेदस वेदवित् अधश्चोर्ध्वं प्रसुता तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलानुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमसेह तथोपलभ्यते नान्तो न चादीन न समप्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वाः ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रबद्धे यतः प्रवृत्ति प्रसुता पुराणि निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वैन्द्वैर्मुक्ता स सुखदुःखसज्ञैर्गच्छन्त्यमूढा पदव्यं व्यतत् न तद्भासयते सूर्यो न शशाङ्को न पावक यद्गत्वा न निवर्तन्ते तद्धामं परमं मम ममय्यवांशो जीवलोके जीवभूतः सनातनः मनश्चेष्टानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैत्तानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रैश्च चक्षुस्पर्शनञ्च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जायं वा गुणावितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यव्यवस्थितः यतन्तोऽप्यकृतात्मानो नयनं पश्यन्तचेतसः यदादित्यगतं तेजो जगद्भास्यतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ ततेजो विधिमामकम् मामा गामाविश्य च भूतानि धार्याम्यहं हमोजसा पुष्णामि चौषधि सर्वात् सोमो भूत्वा रसात्मक अहं वैश्वानरो भूत्वा प्राणिना न देहमाश्रितः प्राणापानसमायुक्तं पचाम्यन्यचतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मतस्मृतिज्ञानपमोहनञ्च वैदेश्य सर्वैरहमेव वेद्यो वेदान्तकृतद्वेदविदेव चाहं द्वामिमो पुरुषो लोके क्षरक्षाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमपुरुषस्सन्ने परमात्मनेत्युदारतः लोकतन्त्रेमाविश्य विभर्तव्यः ईश्वरः यस्मात्
अक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितपुरुषोत्तमः यो मामेव समूढो जानाति पुरुषोत्तमं न सर्वविद्वद् भजति मां सर्वं हावेन भारत इति गुह्यतं शास्त्रम् इदमुक्ततं मया नघ एतदबुद्धवा बुद्धिमांसात् कृतकृतस्य भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तम योगो नाम पञ्चदशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु हरेन्मा हरेन्मा हरेन्मः।